श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय। Afternoon. We will begin the Divya's dance recital program with Lord Nataraja's Puja. As per the tradition, we start the event by offering our respect and prayers to the Supreme God, Lord Nataraja, the King of the dance. Gurave Namaha, Gurucharanarvindabhyam Namaha. Agamartham tu devanam gamanartham prakshatam purve ghantarvam druvyam devata smaralankanam tadeva laksham sudinam tadeva tara valanchandra valantadeva विद्याबलं दैवबलं तदेव लक्ष्मीपदेन्द्रजुगं स्मरामि। सुमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु उत्तरे कर्मण्यविघ्नमस्तु करिष्यमाणस्य कर्मणः निर्विघ्नेन परिसमाप्त्यर्थं नादौ श्रीगुरुगणेशप्रार्थनां करिष्ये। गुरवे नमः गुरुचरणारविन्दाभ्यां नमः। नमो गुरुभ्यो गुरुपादुकाभ्यो नमः परेभ्यः परपादुकाभ्यः आचार्यसिद्धेश्वरपादुकाभ्यो नमोऽस्तु लक्ष्मीपरिपादुकाभ्यः। गुरवे सर्वलोकानां भेषजे भवरोगिणां निधरे सर्वविद्यानां दक्षिणामूर्तये नमः। श्री गुरु परमगुरु परमेष्ठि गुरुपरात्पर गुरु सद्गुरुपादुकाभ्यां नमः। नमस्करोमि प्रार्थयामि। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ अविघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। महागणपतये नमः। प्रार्थनां समर्पयामि नमस्करोमि। पृथिव्यै नमः। आसनदेवताभ्यो नमो नमः। गंगे च यमुने चैव गोदावरी सरस्वती कावेरी नर्मदे सिन्धो जलेऽस्मिन् सन्निधिं कुरु। गन्धाद्याः सर्वतीर्थदेवताः सन्निहिताः सन्तो
हरिश्रीकृष्णकृष्णाद्य भगवतो महापुरुषस्य वासुदेवस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य श्रीब्रह्मणो द्वितीयपरार्धे श्रीहरेः श्वेतवराहकल्पे वैवस्वरमन्वन्तरे कलियुगे प्रथमे पादे रमणकवर्षे ऐन्द्रखण्डे क्रौञ्चद्वीपे भूमण्डलस्य पश्चिमदिग्भागे श्वेतारण्ये अस्मिन् वर्तमाने व्यावहारिके दुर्मुखी नाम संवत्सरे उत्तरायणे वसन्तर्तो वृषभेत्ये वैशाखमासे कृष्णे पक्षे अमायान्तिथो वद्यमन्दवासरयुक्तायाम् शुभतिथि शुभनक्षत्र शुभवार शुभयोग शुभकरणाद्येवं गुणविशेषणविशिष्टायाम् शुभतिथौ यजमानस्य च कुटुम्बानां क्षेमस्थैर्यधैर्यविजयाभिजानुरारोग्यानन्दाख्य अष्टैश्वर्याणामभिवृद्ध्यर्थं धर्मार्थकाममोक्षचतुर्विधपुरुषार्थफलसिद्ध्यर्थं श्रीपरमेश्वराज्ञया परमेश्वरप्रीत्यर्थं यजमानस्य गोत्रोद्भवस्य विष्णुगोत्रोद्भवस्य शिवगोत्रोद्भवस्य जन्मनक्षत्रे मिथुनराशौ जातस्य अरुणकुमारनामधेयस्य पुष्यनक्षत्रे कटकराशौ जातायाः भारतीनाम्न्याः आवयोः कुमार्याः हस्तनक्षत्रे कन्याराशौ जातायाः दिव्यानाम्न्याः कुमारस्य पुष्यनक्षत्रे कटकराशौ जातस्य ध्रुवनामधेयस्य एतेषां जन्मादिद्वादशभावेषु समस्तग्रहचारपीडापरिहारार्थं सह यजमानस्य जन्मनक्षत्रे जन्मराशौ जातस्य मैथ्यूनामधेयस्य तस्य पत्न्याः जन्मनक्षत्रे जन्मराशौ जातायाः लीसानाम्न्याः आवयोः कुमार्याः जन्मनक्षत्रे जन्मराशौ जातायाः मेघानाम्न्याः एतेषां जन्मादिद्वादशभावेषु समस्तग्रहचारपीडापरिहारार्थं चिन्तितसकलसन्मनोरथावाप्त्यर्थं समस्तक्लेशपरिहारार्थं सकलेष्टार्थसिद्ध्यर्थं विशेषतः यजमानस्य कुमार्याः नाट्यारम्भाख्यकर्म कर्तुम् आदौ निर्विघ्नतासिद्ध्यर्थं श्रीमन्महागणपतेः पूर्णानुग्रहसंसिद्ध्यर्थं तथा नाट्याभिमानदेवता श्रीनटशेखरस्य पूर्णानुग्रहसंसिद्ध्यर्थे च यथा सम्भवद्रव्यैः करिष्यमाण नाट्यारम्भाङ्गभूतं ज्ञानाद्युपचारपूजाख्यकर्म करिष्ये आदौ निर्विघ्नतासिद्ध्यर्थं श्रीमन्महागणपतिपूजां करिष्ये भगवते श्रीमन्महागणपतये नमो नमः ध्यायामि ॐ महागणपतिम् आवाहयामि महागणपतये नमः आसनं समर्पयामि स्वागतं कल्पयामि सुस्वागतं महागणपतये पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनं समर्पयामि महागणपतये नमः स्नपयामि स्नानं समर्पयामि वस्त्रार्थे अक्षरान् समर्पयामि उपवीतार्थे अक्षरान् समर्पयामि आभरणार्थे अक्षरान् समर्पयामि दिव्यपरिमलगन्धं समर्पयामि सुवर्णाक्षरान् समर्पयामि मल्लिकादिनानाविधानि परिमलपत्रपुष्पाणि च समर्पयामि नाम पूजां करिष्ये श्रीसुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः कालचन्द्राय नमः गजाननाय नमः सर्वसिद्धिप्रदायकाय श्रीमन्महागणपतये नमो नमः नाम पूजां समर्पयामि गणपतये धूपं कल्पयामि दीपं कल्पयामि भागशः फलानि निवेदयामि प्राणोपानो व्यानो दानः समानाः कृपया प्रतिगृह्यताम् उत्तरापोषणं समर्पयामि नैवेद्यं विसर्जयामि पूगीफलताम्बूलं निवेदयामि मङ्गलनीराजनं दर्शयामि मन्त्रपुष्पं समर्पयामि प्रदक्षिणं समर्पयामि नमस्कारान् समर्पयामि सर्वोपचारपूजाः समर्पयामि अनया पूजया विघ्नकर्ता विघ्नहर्ता गणपतिः प्रियतां सुप्रीतः सुप्रसन्नो वरदो भवतु करिष्यमाण नाट्यारम्भाङ्गभूतं नटशेखरपूजां तथा नूपुरपूजां च करिष्ये आदौ तरङ्गपीठपूजां करिष्ये पद्माय नमः प्रभायै ओ पद्माय नमः वामायै नमः ज्येष्ठायै नमः रौद्र्यै नमः काल्यै नमः कलविकलिन्यै नमः बलविकलिन्यै नमः बलप्रमदिन्यै नमः सर्वभूतरमन्यै नमः मनोन्मन्यै नमः नमो भगवते सकलगुणात्मशक्तियुक्ताय अनन्ताय योगपद्मपीठात्मने नमः स्वर्णमयपीठं कल्पयामि स्वात्मसंस्थमजं शुद्धं त्वामद्य परमेश्वर अरण्यामिव हव्याशं यन्त्रे त्वावाहयाम्यहम् आवाहनं करिष्ये बिम्बे त्वावाहयाम्यहम् आवाहनं करिष्ये वन्देहरं वरदशूलकपालहस्तं साभीतिमद्रसुतयोज्ज्वलदेहकान्त्या वामोरुपीठगतया निजवामहस्तं यस्तारुणात् फलयुजा परिलब्धदेहम् अस्मिन् बिम्बे अस्मिन् नूपुरो च भगवन्तं नाट्याभिमानिदेवतां श्रीनटशेखरं ध्यायामि
नटशेखरम् आवाहयामि नटशेखराय नमो नमः स्थापयामि पूजयामि आवाहित नटशेखराय नमः ध्यायामि ओम बिभ्रदोर्भ्यः कुडारं मृगमभयवरो सुप्रसन्नो महेशः सर्वालङ्कारदीप्तः सरसनिर्लयो व्याघ्रचर्मात्तवासाः ध्येयो मुक्तापरागामृतरसकलिताद्रिप्रभः पञ्चवक्त्रस्त्रक्षः कोटीरकोटिघटिततुहिनरो चिष्कलोत्तुङ्गमूलिः नटशेखरं ध्यायामि ध्यानं समर्पयामि आगच्छागच्छ विश्वात्मन् स्थाने छात्रस्थिरो भव यावत् पूजा करिष्येऽहं तावत् त्वं सन्निधिर्भव पुनरपि आवाहयामि रत्नैर्नानाविधैर्युक्तं स्वर्णपीठं विराजितम् आसनं देवदेवेशं प्रीत्यर्थं प्रतिगृह्यतां रत्नसिंहासनं समर्पयामि स्वागतं कल्पयामि सुस्वागतं नटराज नमस्तेस्तु आपदारुणवतारक ग्रहाणपाद्यं देवेश मम सौख्यमिवर्धय पाद्यं समर्पयामि व्यक्ताव्यक्तस्वरूपाय नाट्याधिपतये नमः मया समर्पितो भक्त्या दिव्यार्घ्यं प्रतिगृह्यताम् अर्घ्यमर्घ्यं समर्पयामि मन्दाकिन्यास्तु यद्वारि सर्वपापहरं शुभं तदिदं कल्पितं देव सम्यगाचम्यतान्वय मुखे आचमनीयमाचमनं च समर्पयामि स्नपयामि स्नानं कारयिष्ये अपवित्रः पवित्रो वा सर्वावस्थाङ्गतो विव यस्मरेत् पुण्डरीकाक्षं सबाह्याभ्यन्तरश्रुतिः मलापकर्षणस्नानं समर्पयामि ॐ क्षीरं दधिकृतं चैव मधुशर्करजायुतं पञ्चामृतानि स्नपनं ग्रहाण नटशेखर पञ्चामृतस्नानं कल्पयामि नदीनाञ्च नदानाञ्च समाहृतमिदं जलं स्नानार्थं ते प्रयच्छामि ग्रहाण परमेश्वर अमृताभिषेकस्नानं स्नानानन्तरं स्नानाङ्ग आचमनं च समर्पयामि वेदसूक्तसमायुक्ते यज्ञसाङ्गसमन्विते सर्ववर्णयुते देववाससीं प्रतिगृह्यतां वस्त्रार्थे अक्षरान् समर्पयामि यज्ञोपवीतं सहजं ब्रह्मणा निर्मितं पुरा आयुष्यं भववर्चस्यम् उपवीतं ग्रहाणभोः उपवीतार्थे अक्षरान् समर्पयामि किरीटहार केयूररत्नकङ्कणमेखलाः अङ्गुलीयकरत्नानि भूषणानि प्रगृह्यतां पादानि मुकुटान्तं सर्वाभरणानि समर्पयामि श्रीखण्डं चन्दनं दिव्यं गन्धाढ्यं सुमनोहरं विलेपनं सुरश्रेष्ठचन्दनं प्रतिगृह्यतां दिव्यपरिमळगन्धं चन्दनं च समर्पयामि अक्षरान् शुभदान् देव हरिद्राचूर्णमिश्रितान् अर्पितान् स्वीकुरुस्वच्छान् नटराज नमोस्तुते सुवर्णाक्षरान् समर्पयामि मल्लिकानि सुगन्धीनि मालत्यादीनि वै प्रभो मया हृतानि पूजार्थं पुष्पाणि प्रतिगृह्यतां पुष्पाणि समर्पयामि नाम पूजां करिष्ये महादेवाय नमः महादेवाय नमः महेश्वराय नमः शंकराय नमः वृषभध्वजाय नमः कृत्तिवासुदे नमः सावाङ्गनाशनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः हराय नमः पार्वतीपतये नमः रुद्राय नमः शिवाय नमः द्वादशनाम पूजां समर्पयामि अष्टोत्तरशतदिव्यनामार्चनं करिष्ये शिवाय नमः महेश्वराय नमः शम्भवे नमः पिनाकिने नमः शशिशेखराय नमः वामदेवाय नमः विरूपाक्षाय नमः कपर्तिने नमः नीललोहिताय नमः शंकराय नमः शूलपाणये नमः खट्वाङ्गिने नमः विष्णुवल्लभाय नमः शिवविष्टाय नमः अम्बिकानाथाय नमः श्रीकण्ठाय नमः भक्तवत्सलाय नमः भवाय नमः शर्वाय नमः त्रिलोकेशाय नमः श्रीकण्ठाय नमः शिवाप्रियाय नमः उग्राय नमः कपालिने नमः कामारये नमः अन्धकासुरसूदनाय नमः गंगाधराय नमः ललाटाक्षाय नमः कालकालाय नमः कृपानिधये नमः भीमाय नमः परशुहस्ताय नमः मृगपाणये नमः जटाधराय नमः कैलासवासिने नमः कवचिने नमः कठोराय नमः त्रिपुरान्तकाय नमः वृषाङ्काय नमः वृषभारूढाय नमः भस्मोद्भूरितविग्रहाय नमः सामप्रियाय नमः स्वरमयाय नमः त्रयीमूर्तये नमः अनीश्वराय नमः सद्वज्ञाय नमः परमात्मने नमः सोमसूर्याग्निलोचनाय नमः हविषे नमः यज्ञमयाय नमः सोमाय नमः पञ्चभद्राय नमः सदाशिवाय नमः विश्वेश्वराय नमः वीरभद्राय नमः गणनाथाय नमः प्रजापतये नमः हिरण्यरेतसे नमः दुर्धर्षाय नमः गिरीशाय नमः गिरीशाय नमः अनघाय नमः भुजङ्गभूषणाय नमः भर्गाय नमः गिरिधन्विने नमः गिरिप्रियाय नमः कृत्तिवासवे नमः परारातवे नमः भगवते नमः प्रमथाधिपाय नमः मृत्युञ्जयाय नमः सूक्ष्मतनवे नमः जगद्गुरवे नमः जगद्व्यापिने नमः व्योमकेशाय नमः महासेनजनकाय नमः चारुविक्रमाय नमः रुद्राय नमः भूतपतये नमः स्थानवे नमः अहिर्बुद्ध्याय नमः दिगम्बराय नमः अष्टमूर्तये नमः अनेकात्मने नमः सात्विकाय नमः शुद्धविग्रहाय नमः शाश्वताय नमः खण्डपरशवे नमः अजाय नमः पाशुभवचकाय नमः मृडाय नमः पशुपतये नमः
देवाय नमः महादेवाय नमः अम्जनाय नमः हरजे नमः पूषरत्नभिरे नमः अम्जग्राय नमः दक्षाध्वरहराय नमः हराय नमः भगनेत्रभिरे नमः अम्जक्ताय नमः सहस्राक्षाय नमः सहस्रपदे नमः अपवर्गपदाय नमः अनन्ताय नमः तारकाय नमः परमेश्वराय नमः परमक्लेशहारिणे श्री हठशेखरमूर्तये नमो नमः नित्यष्टोत्तरशतदिव्यनामार्चनपूजां तव दिव्य चरणारविन्दयोः समर्पयामि वायुवात्मना दुग्धधूपं कल्पयामि वनस्पतिरसोद्भूतो गन्धाढ्यः सुमनोहरः आग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यतां दिव्यधूपं कल्पयामि ज्योतिःशुक्लन्तरेणश्च देवानां सततं प्रियः प्रभाकरो महातेजा दीपोऽयं प्रतिगृह्यतां दिव्यदीपं च कल्पयामि धूपदीपानन्तरमाचमनं समर्पयामि निवेदनार्थे प्रोक्ष्य परिशिष्य शङ्खारि भक्त्यन्वर्तेन परिशिञ्चामि कामधेनो स्मरामि शङ्खारि पञ्चमुद्रां प्रदर्शयामि धेनुमुद्रया अमृतीकरोमि अमृतमस्तु पूर्वापोषणं समर्पयामि प्राणाय नमः अपानाय नमः व्यानाय नमः उदानाय नमः समानाय नमः देवेभ्यो नमः ब्रह्मणे नमः आवाहित नरशेखरमूर्तये नमः निवेदनार्थे पुरतस्थापितानि एतानि बहुमयफलानि सङ्गरीक्षस्व निवेदयामि फलानि इमानि रम्याणि स्थापितानि तवाकृतः तेन मे सुफलाप्तिर्भवेत् जन्मनि जन्मनि सफलं सकुटुञ्चैव कदळीनाळिकेरवान् इक्षुदण्डसनारङ्गफलानि स्वीकुरुष्व भो पुरतस्थापितानि फलानि निवेदयामि उत्तरापोषणं समर्पयामि नैवेद्यं विसर्जयामि पूगीपवसमायुक्तं नागवल्यादलयुतं चूर्णं कर्पूरसंयुक्तं ताम्बूलं प्रतिगृह्यतां ताम्बूलं च निवेदयामि अथ दिव्यनीराजनं करिष्ये अथ दिव्यनीराजनं करिष्ये कर्पूरदीपं सुमनोहरं प्रबोधयामि ते देववरप्रसीदभो आगान्धकारं त्वरितं निवारय प्रज्ञानदीपं मनसि प्रदीपय ज्योतिःशुक्लन्तरेणश्च देवानां सततं प्रियः प्रभाकरो महातेजा दीपोऽयं प्रतिगृह्यतां पञ्चवर्तिसमायुक्तं कर्पूरज्वालयायुतं नीराजनमिदं देवगृहाण परमेश्वर सपरिवाराणि श्री नरशेखरमूर्तये नमः महागणपतये नमो नमः दिव्यनीराजनं सन्दर्शयामि रक्ष रक्षां धारयामि देवता रक्षां शिरसा गृह्णामि सर्वत्र रक्षां धारयामि सर्वत्र रक्षां धारयामि मन्त्रैः प्रार्थनापूर्वकं पुष्पाञ्जलिं करिष्ये शुद्धस्फटिकसङ्काशं शुद्धविद्याप्रदायकं शुद्धं पूर्णं चिदानन्दं सदाशिवमहं भजे बिभ्रतोर्भिकुटारं मृगमभयवरौ सुप्रसन्नो महेशः सर्वालङ्कारदीप्तः सरसिजनिलयो व्याघ्रचर्मात्तभासाः हेयो मुक्तावरागामृतरसकलिताद्रिप्रभः पञ्चवक्त्रः द्रक्षः कोटीरकोटिघटितकुहिनरोच्चिष्टुलोत्तुङ्गमौलिः गुरुब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः अखण्ड मण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः विघ्नेश्वर महाभाग सर्वदेव नमस्कृत मया आरब्धम् इदं कर्मं निर्विघ्नं कुरु मङ्गलं वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ अविघ्नं कुरु मे देव सर्व कार्येषु सर्वदा हरशम्भो महादेव विश्वेश्वर विश्वेश अमरवल्लभ शिवशङ्कर सर्वात्मं नटराज नमोस्तुते मृत्युञ्जयाय रुद्राय नीलकण्ठाय शम्भवे अमृतेशाय शर्वाय नटराजाय ते नमः महादेव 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 दयानिधे भवानेव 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 गतिर्मम यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि विनश्यन्ति प्रदक्षिणपदे पदे
प्रदक्षिणं समर्पयामि पुरसा शिरसा दृष्ट्या मनसा वचसा तथा तद्भ्यां कराभ्यां कर्णाभ्यां साष्टाङ्गं प्रणमाम्यहम् नमस्कारान् समर्पयामि सर्वोपचारपूजा समर्पयामि सर्वोपचारपूजा समर्पयामि अनेन यथाशक्त्युपचारपूजनेन भगवान् सर्वदेवात्मकः श्रीनटशेखरः प्रियता सुप्रीतः सुप्रसन्नो भरतो भवतु स्फुरस्फुर प्रस्फुर प्रस्फुर घोर घोर तरतनरूप चट चट प्रचट प्रचट कह कह वम बन्ध बन्ध घातय घातय नमः ಯಾರಗ ಕೊಟ್ಬಿಡಿ ಹೊರಗಡೆ ತಗೊಂಡು ಹೊಡೆಯೋದು स्वस्ते कुशलमस्मृतिराजुरस्तु गोहस्तिवादि धनधान्यसमृद्धिरस्तु ऐश्वर्यमस्तु विजयोस्तु विमुक्षयोस्तु सौभाग्यमस्तु सततं हरिभक्तिरस्तु इष्टार्थसम्प्राप्तिरस्तु तन्मङ्गलानि auditorium to grace our daughter, our engagement. We are truly honored your presence. Good afternoon. I am Arun Chikkanna, Divya's father. It is with great pleasure that we present the dance side of our daughter Divya, who worked very hard for the past 9 years under the guidance of Guru Lisa Joseph. It is my pleasure to welcome you all to this program. It's your presence, blessing, your encouragement and your support that will add grace and beauty to Divya's performance today. Today we are also blessed to have a bunch of musicians who are agreed to make time and accompany the dance performance. I take great pleasure in welcoming
the orchestra team for today's program. Vocalist Soumya Balaji, Balaskandan on violin, Mridangam on Prakash Rao, Bhavani Prakash on flute. MC will introduce them as we go ahead with the event. We are blessed to have a people coming over from far off cities from all over USA to attend the event today. Indeed, it's a great pleasure to have Divya's aunt from India to witness and take pride in her achievement today. We also have a loving and supporting family who have flown from various cities, from Chicago. Of course, we have a wonderful friends right here. We welcome you all. So, MC for today will be my sister, Hema Kantaraju. So, I will hand over the mic to her to guide you all through the program. Thank you. Ladies and gentlemen, my name is Hema Kantaraju. I'm Divya's aunt. I'm going to be the host for today's program. My family and I are so excited to be here to watch Divya's program. We are so proud of Divya for all her achievement and for all her hard work and dedication she put in. A warmest welcome to all of you here. It's a special day. And before beginning the program, I have a humble request to kindly switch off your cell phone or put them on the vibrate or the silent mode. Once again, I wish you all a very good afternoon, ladies and gentlemen. First, I will take a few minutes to talk about the origin of Bharatanatyam. As you all know, Bharatanatyam is one of the most popular classical dance forms, which originated 2000 years ago from Hindu temple in Tamil Nadu, located in south of India. The god and goddesses pleaded the Lord Brahma to create another Veda that would be simple for the common man to understand. So Lord Brahma created the Pancham Veda, which is the fifth Veda called Natya Veda, which is an essence of all the other four Vedas. After creating this Natya Veda, Lord Brahma gave this to sage Bharata and asked him to propagate this on earth. So following his words, sage Bharata wrote Natya Shastra. So the name Bharatanatyam came from sage Bharata. In olden days, it was performed mostly by the women artists called Devadasis in the temple as a form of worship. Over the years, this form of religious dance passed on from generation to generation and ultimately evolved into a dance form that is here today. The dance Bharatanatyam is extremely traditional and specially known for its precise and graceful movements and the lively expression
and in its unique storytelling. The word Bharatanatyam, made up of three terms. Bha means bhava or the expression. Ra, the melody or the raga. Ta meaning the thala or the rhythm. So it is a communion of expression, melody and rhythm. In this dance performance, the artist made use of this beautiful hand and eye movement to convey a certain message. This Bharatanatyam comprises of three elements. Nrit, which is the rhythmic element, which interprets the language of rhythm with the help of the body movement. Natya, which is a dramatic element, which gives the dramatic aspect to the drama. Nritya, it's the combination of rhythm with expression, conveys a poetic meaning with the help of expression, rhythmic steps and postures. Arangetram. Arangetram is a word, it's a Tamil word. Aranga meaning the raised floor or the stage, and etram meaning the climbing. So Arangetram means ascending of the stage. It is the culmination of many years of learning dance, and it is the graduation ceremony. As with our other graduation ceremony, it denotes the attainment of certain skills. In this case of Bharatanatyam, it denotes the successful completion of series of dances. Now I would like to talk about my niece Divya. Divya is a beautiful, passionate and graceful dancer. She started dancing at the age of 5 under the guidance of Srimati Sudarshana Srinivasan, and when she was 9 years old, she continued her dance under the guidance of Lisa Joseph. She is here today. She enjoys performing Bollywood dances. She also likes to choreograph. She has choreographed many dance programs. She also participated in a number of dance programs through several cultural organizations. She was a captain of the school varsity tennis team, vice president of the Spanish Honor Society, and she is also an active member of the Math and National Honor Society. In addition to the school activities, she volunteers at multiple soup kitchens. And beginning in this fall, she will be pursuing her undergraduate studies at Stony Brook University in New York. So with this introduction, we'd like to start the program. Arangetram. Dance. It starts with a Pushpanjali. The word Anjali means offering, the occasion, and remove all the obstacles. And followed by this program, the song performance, she will be doing the second one, which is Alaripu. Alaripu means the flowering bud. It is considered to be a warm-up piece of the dancer, which is based on the rhythm alone, brings out the special charm of the pure dance. The movements of Alaripu relax the dancer's mind, and thereby her mind loosens and coordinates the limbs and prepares her for the dance. Rhythm has a rare capacity to invoke concentration. Pushpanjali is composed by
Dr. Murali Krishna, and it's in Raga, Arabi. And Alarabiu is composed by Tanjori Potter and Raga Tisra. So please join me in welcoming Divya onto the stage to start the program. And then comes Acharya Devo Bhava. Acharya is a Guru. Guru is the one who gives the knowledge to his students. Helps the way they would take it from one step further. Here I would like to say a few words about Guru Lisa Joseph. She started her initial training in Bharatanatyam under the guidance of Srimati R.L.V. Usha. She completed her Arangetram in 1992. She continued her training under Kalanilayam Chandama, who was a disciple of Kalamandalam Kalyani Kuttiyam. She also learned Mohiniyattam, which is a classical dance form from Kerala. She also received the training under the training courses from Manjari Chandrasekharan and the renowned Shanta Dhananjaya. Lisa's current guru, Srimati Shamala Surendra of Dharani Performing Arts, who is a senior disciple of Dhananjayans and Kalanidhi Narayan. Lisa established Natya Mudra School of Dance 12 years ago. The school is dedicated to providing quality training of Bharatanatyam and other traditional Indian dances to children and to others. Lisa has choreographed over 100 items that include classical, fusion and folk songs. She has performed at various venues in India and the United States and has conducted several workshops and lectures, demonstrations at libraries, art centers, non-profit organizations and multinational corporations and schools. With this, let's move on to the next item, Jatiswaram. This is a pure form of dance and it's a beautiful synthesis of rhythmic syllables, which is called the jatis, and the melody, the swaras. It combines the poses of sculptures and harmonious footwork set to the complicated rhythm. Jatiswaram is in Rit piece, which means it is a pure dance, which weaves together a complex patterns of dance units, graceful movements and mudras are the hallmark of this piece. And this doesn't have
Rosahila. The composer is Tanjori Kondar and its raga Kalyani and Tala Rupak. Let's say Divya is ready.